अस्तु मान्यः मङ्गलाचरणं कुर्मः। ॐ विश्वानिदेव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिर्हृदिमन्तोष्टुयमानोऽप्यगुणो विभुर्विजयते तरान्। पूर्वार्धे कथिताः सूर्यपञ्च आ, पूर्वार्धे कथिताः सूर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकाध्यायनपतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नम ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे अ, कतितः पाठः आसीत्? एकचत्वारिंशो वा? आम्, द्विचत्वारिंशः पाठः प्रवृत्तः अस्मिन् पाठे। तत्र अस्माभिः सूत्रं पठितम् आदौ। आम्, असूर्यललाटयोर्दृशितपोः इति। असूर्यम् इत्यत्र असूर्यमिति असमर्थसमासः भवति। किमर्थम् असमर्थसमासः एषः इति तत्र सामर्थ्यस्य अभावः कथं भवति इति अस्माभिः विस्तरेण अत्र चर्चा कृता। ततः परम् उदाहरणानि अत्र दृष्टानि। आम्, असमर्थसमासः कुतः भवति इति मूले एव उक्तं, दृशिना नयः सम्बन्धात्। तथा सूर्यं न पश्यन्ति इति असूर्यं पश्याः राजदाराः ललाटं तपः सूर्यः। एवं सूर्यं पश्याः ललाटं तपः इति उदाहरणद्वयम् अत्र अस्माभिः साधितम्। ततः मान्याः अस्माभिः आम्, अग्रिमं सूत्रं पठितुमारब्धम्। उग्रं पश्येरं मदपाणिन्धमाश्च इति। अस्य सूत्रस्य तत्र अर्थः दृष्टः यत् प्रकृते एते शब्दाः केचन खश् प्रत्ययान्ताः निपात्यन्ते। उग्रं पश्य इति इरम्मद इति पाणिन्धम इति च खश् प्रत्ययान्ताः एते शब्दाः निपात्यन्ते। आम्, ततः उग्रं पश्यः इति उदाहरणं साधितम्। उग्रमिति क्रियाविशेषणं भवति इत्युक्तं तस्मिन् पदे तस्मिन् उपपदे सति दृशेः खश् प्रत्यये सति मुमागमादिकं सर्वं कृत्वा तत्र उग्रं पश्यः इति उदाहरणं साध्यते। आम्, इतः परमस्माभिः पठनीयं वर्तते। एतावान् विषयः गते पाठे प्रवृत्तः। एषः द्वाचत्वारिंशः पाठः आसीत्। अधुना त्रिचत्वारिंशः पाठः पूर्वकृदन्तप्रकरणस्यास्य अस्माकं क्रमे आरब्धो भवति मान्यः। आम्, इदानीं तत्र द्वितीयः शब्दः कः निपातितः? इरं मदः। तद्विषये किं कथयति पश्यन्तु। इरोदकम्। इरा इरा अर्थात् उदकम् इत्यर्थः। एकक्षणम्। हम्म, हम्म। इरा अर्थात् उदकम्। उदकं नाम जलम्। तस्य तस्य एकः पर्यायवाचकः शब्दः संस्कृते भवति इरा। कोऽर्थः? उदकम् इति। हम्म। तेन माद्यति। हम्म।
अथवा दीप्यते। तत्र एषः माद्यति इति धातुः मदीहर्षे इति षण्विकरणः धातुः भवति। मदीहर्षे षण्विकरणो नाम दिवादिगणे पठितः भवति। हम्म, तर्हि इरा अर्थात उदकं तेन माद्यति, अथवा दीप्यते। माद्यति एतस्य अत्र कः अर्थः स्वीकृतः वर्तते? दीप्यते। माद्यति अर्थात् दीप्यते। दीप्यते अर्थात् प्रकाशते। हम्म? अबिन्धनत्वात्। हम्म? अप् इन्धनं भवति तस्य। हम्म? इन्धनम् अर्थात् तत्र कस्यचित् यन्त्रविशेषस्य चालनाय अ, उपयुज्यमानः पदार्थविशेषः इन्धनम् इत्युच्यते। हम्म। तत्र इन्धे दीप्यते अग्निः अनेन, नाम अग्नेः प्रज्वालनं करोति यत्, तत् इन्धनं भवति। अस्य पर्यायशब्दाः इध्मम्, एधः, समिध्, एधम्, अ, इत्यादीनि तत्र इत्यादयः पर्यायशब्दाः भवन्ति। वर्तमानकाले यथा वयं यानं चालयामः, तस्मिन् याने पेट्रोल् स्थापयामः, पेट्रोल् अपि इन्धनं भवति। डीजल् स्थापयामः, तदपि इन्धनं भवति। एरोप्लेन् चालयितुं तत्र तादृशः एव तरलपदार्थविशेषः स्थाप्यते। पेट्रोल् डीजल् तु न भवति, भिन्नं किमपि भवति, तदपि इन्धनम् अस्ति। एवं रीत्या अत्र किम् उच्यमानमस्ति नाम, इरा अर्थात् उदकं तेन माद्यति अर्थात् दीप्यते, अर्थात् प्रकाशते। कुतः? अबिन्धनत्वात्, नाम अप् इन्धनम् अस्ति तस्य। अप् भवति जलं, नित्यबहुवचनान्तः शब्दः भवति। अत्र पश्यन्तु, अप् पूर्वरूपेण उक्तमस्ति खलु, अप् प्लस् इन्धनम् अबिन्धनम्। तस्य भावः अबिन्धनत्वं, तस्मात् अबिन्धनत्वात् एवमस्ति। नाम अप् अप् नित्यबहुवचनान्तशब्दः इति मया उक्तं खलु। आपः प्रथमा, अपः द्वितीया, अद्भिः तृतीया, अद्भ्यः चतुर्थी, अद्भ्यः पञ्चमी, अपां षष्ठी, अप्सु सप्तमी। एकवचनं द्विवचनं न भवति, नित्यबहुवचनान्तमेव जलार्थे। यदा चषके जलं पूरितं यदि, तर्हि तस्य जलस्य कथनाय अप् इति शब्दः प्रयोक्तव्यश्चेत् नित्यबहुवचनान्ततः एव प्रयोगः भविष्यति। कथं? चषके इमाः आपः सन्ति, एवं वक्तव्यं भवति। अस्तु, तर्हि अबिन्धनत्वात् दीप्यते। हम्म? अपि च तत्र किमुक्तम्? इरा यदस्ति अर्थात् उदकं तेन माद्यते अर्थात् दीप्यते। कथं? यतः तस्य इन्धनम् एव अप् भवति, अर्थात् उदकं भवति, अर्थात् इरा भवति, अर्थात् जलं भवति। तादृशः मेघज्योतिः इरम्मदः भवति इति भावः। इदानीं तडित् पतति खलु, लैट्, यदा तत्र आकाशे अ, मेघसमूहस्य परस्परं घट्टनं भवति अथवा घर्षणं भवति, तदा भयंकररूपेण अत्यंतं शक्तिशालिनी तड़ित पतति। जो लाइट गिरती है ना, बिजली गिरना जैसे हिंदी में कहते हैं, तत्र तदर्थं संस्कृतेन तडित् इति शब्दः वर्तते, तकारान्तः, स्त्रीलिङ्गे। हम्म। तादृशः सः तादृशं तत् मेघज्योतिः इरम्मदः इति उच्यते। हम्म। वयम् इदानीं वस्तुतः तु देशे बहुत्र, भारते अस्माकं विद्युतः निर्माणं भवति। विशिष्य अस्माकं हिमाचले, उत्तरभारते तावती विद्युत् निर्मीयते यत् प्रायशः हाफ् आफ् इण्डिया
कृते विद्युत् हिमाचलात् गच्छति, यतः अत्र पञ्च नद्यः याः वर्तन्ते, पञ्चापः, पञ्चानाम् अपां समाहारः पञ्चापः, तासां प्रवाहः हिमाचलादेव भवति। तिस्रः तु साक्षात् हिमाचलात् निर्गच्छन्ति, रावी, सतलुज, व्यास अर्थात् बिपाशा इत्यादयः। तर्हि तासु नदीषु डैम निर्मितं भवति, जलस्य अवरोधं कुर्वन्ति, अत्यन्तम् उच्छ्रायात् जलं पातयन्ति अधः भूमौ। भूमौ तत्र यन्त्राणि भवन्ति, तत्र जलस्य पातेन तत्र तडित् उत्पद्यते, पुनः तत्र यन्त्राणि भवन्ति, तानि यन्त्राणि तडितः सञ्चयं कुर्वन्ति, तस्य सञ्चयं कृत्वा ते अग्रे सा तडित् प्रेष्यते। तेन एव वयं नाम बहुविधानि कार्याणि कुर्मः। सा एव तडित् कारणम् अस्ति यत् वयम् आन्लैन् पठन्तः स्मः, सर्वं तत्र मानवस्य आविष्कारभूतम् एतत् सर्वम् अग्रे प्रवृत्तं वर्तते। पुराणासीत् इति नास्ति, एतत् प्राकृतिकम् अस्ति, प्रकृतेः अनुकरणं मानवेन कृतम्। तेन दृष्ट्वा मेघेऽपि विद्युत् उत्पद्यते, क्वचित् पतति चेत् विनाशयति, तर्हि तु शक्तिः अस्ति। कथं सा विद्युत् उत्पन्ना भवति इति चेत् जलस्य घर्षणेन। अतः नाम तादृशं मेघज्योतिः, यत् मेघज्योतिः, ज्योतिः शब्दः नपुंसकलिङ्गे, ज्योतिः, ज्योतिषि, ज्योतिंषि, परन्तु मेघज्योत्यर्थे, मेघज्योतिरर्थे इरम्मद शब्दः तु पुल्लिङ्गे, अतः इरम्मदः इत्युच्यते। तर्हि अत्र किं भवति? आम्, तद् इरया माद्यति, वस्तुतः एतत्तु इरम्मदः इति यद् उदाहरणं प्रकृते निपातितं वर्तते, तस्य उदाहरणस्य अर्थकथनं ग्रन्थकारेण क्रियमाणं वर्तते। वस्तुतः अत्र अस्माकं कार्यं किमस्ति? अस्माकं कार्यं वर्तते इरं मदः इति एतस्य उदाहरणस्य रूपसिद्धिः करणीया। सम्यक्। तदर्थं तदर्थम् आदौ अत्र ग्रन्थकारेण इरा शब्दस्य अर्थः उक्तः। मदीहर्षे इत्यस्य कः अर्थः? दीप्यते इति अर्थः अत्र माद्यति एतस्य ग्राह्यः। यद्यपि हर्षार्थकः एषः धातुः, तथापि धातूनाम् अनेकार्थत्वम् इति सिद्धान्तं पुरस्कृत्य प्रकृते प्रकाशार्थकः एषः धातुः ग्राह्यः। सम्यक्। तर्हि इरया माद्यति इति लौकिकविग्रहः अत्र भविष्यति। ततः उग्रं पश्येरं मदपाणिन्धमाश्च इत्यनेन सूत्रेण इरं मद इति शब्दः साक्षात् निपात्यते, परन्तु किं किं निपात्यते इति चेत्, इरया माद्यति इति विग्रहे इराट्टा, इरया तृतीया अस्ति खलु, इराट्टा मद्। हरि ओम्। हरि ओम्। अस्तु, एकक्षणं म्यूट् करोमि। मम शब्दः श्रूयते खलु? आं महोदय, श्रूयते। अस्तु। तर्हि इराट्टा मद् खश्, खशः अवशिष्यते अ। हम्म? इदानीम् अत्र किं जायते? मतिहर्षे इति शन् विकरणः धातुः इत्युक्तं खलु, नाम दिवादिगणस्थः धातुः खलु इत्युक्तं खलु। अतः खश् अस्ति षित्, तादृशे शिति परतः कर्तरि शप् इति शपं प्रबाध्य दिवादिभ्यः शन् इत्यनेन शन् प्राप्तः भवति। शन् यदि स्यात् तर्हि तत्र शनः श्रवणं स्यात् इरं मदः इत्यत्र, परन्तु इत्यत्र अत्र तु शन् कुत्रापि न श्रूयते। यदि शन् स्यात् तर्हि इरं मद शन् खश्, शनः य अवशिष्येत। ततः परं मद धातोः दीर्घः अपि स्यात्, शमामष्टानां दीर्घः शनि इति अस्ति प्रायः इति स्मरामि। एकक्षणं, तदेव अस्ति वा इति एकक्षणम्। तदेव अस्ति वा इति परं पश्यामः। माद्यति, हा अत्र पश्यन्तु, अत्र पश्यन्तु, यस् तदेव अस्ति। नाम शनि परतः शमादयः केचन धातवः भवन्ति, तत्र मद् धातुः अपि अन्तर्भूतः भवति, तत्र तस्य अकारस्य दीर्घः भवति उपधाभूतस्य, अतः माद्यति इति अपि स्यात्। ततः किं स्यात्? ततः
इरं माद्यः, इरं माद्य खश् खश अवशिष्टः, इरं माद्य प्लस् अ पररूपे सति इरं माद्यः इति अनिष्टं रूपं स्यात्। इरं माद्यः इति प्रयोगः तु न श्रूयते, इरं मदः इत्येव प्रयोगः श्रूयते। अतः अत्र निपातनस्य प्रयोजनम् अग्रे कथयति। किं कथयति? इह निपातनाच्छन्न इति। अर्थात् इह नाम अस्मिन् प्रयोगे, इरं मदः इति प्रयोगे निपातनात् नाम निपातनकारणात् श्यन् इति विकरणप्रत्ययः न भवति, अतः निपातनं कृतम्। अन्यथा पाणिनिना पुनः अत्र शनः बाधनाय इतोपि सूत्रं किमपि रचनीयम् अभविष्यत्। अतः बहु गौरवं न भवतु, पृथक्तया इरं मद इति शब्दस्य साधनाय बहूनि सूत्राणि निर्मातव्यानि इति नास्ति। साक्षात् अत्र शब्दस्य निपातनं कुर्मः। निपातनलक्षणं च मध्ये मध्ये अहं स्मारयन्नेव भवामि यत् तत्र किं सिद्धप्रक्रियस्य शब्दस्य निर्देशः निपातनं भवति तावदेव। अतः शनः अभावः निपातनवशात् अत्र भवति। इरा मद खश्, इरा मद अ, इरा मद खित्यनव्ययस्य इत्यनेन इरा इत्यत्र विद्यमानस्य आकारस्य ह्रस्वः भवति। इर मद अरुर्द्विषदजन्तस्य मम इत्यनेन मुमागमः भवति। इरम मद मकारस्य अनुस्वारः मौनुस्वारः इत्यनेन अनुस्वारस्य हि परसवर्ण इत्यनेन परसवर्णत्वेन पुनः मकारः एव लभ्यते। इदं मदः। अतः मेघज्योतिषः इदं नाम भवति इरं मदः इति। स्पष्टं वा मान्यः? आं महोदय, आ, स्पष्टमस्ति। इदानीम् अन्तिमः शब्दः यः निपातितः सूत्रे, तच्छब्दविषये कथयति ग्रन्थकारः। कः शब्दः अस्ति अन्तिमः? पाणिन्धमः इति। तस्य आदौ अर्थं कथयन्नस्ति विग्रहं प्रदर्श्य। किं कथयति? आम्, तत्र पाणयो, पाणयः, पाणिः, पाणी, पाणयः, हस्तार्थे पाणिशब्दः प्रयुज्यते इति भवन्तः जानन्ति एव। भिन्न भिन्न भाषासु तु पाणिशब्दस्य भिन्नः अर्थः। पानी इति हिन्द्यां जलस्य कृते वदन्ति। नार्थ उत्तरभारतस्य बह्वीषु भाषासु नकारस्य णत्वम् उच्यते। यथा तमिल्नाडु मध्ये लक्ष्मणन् महोदय अस्ति, अत्र नकारस्य णत्वं बहुधा वदन्ति ते। तदेव तेषां संस्कृते अपि प्रभावः श्रूयते। यत्र णत्वं नापेक्षितं तत्रापि कदाचित् आगच्छति तेषां मुखात्। अतः उत्तरभारते पानी एतस्य नकारस्य ण इति वदन्ति, विशिष्य हिमाचल, पंजाब, हरियाणा, राजस्थान इत्यादिषु, जम JNK मध्ये भी पानी पानी पीना है भाई, यानी तथा रीत्या। अस्तु, तत्र तु भिन्नः अर्थः, परन्तु तत्र पाणि शब्दः नाम संस्कृते ह्रस्व इकारान्तः हस्तार्थे भवति। पाणयो ध्मायन्ते अस्मिन्। ध्मा ध्मायन्ते अत्र धातुः यः भवति सः भवति ध्मा शब्दाग्निसंयोगयोः, शब्दकरणे अपि च अग्निसंयोगकरणे च। यथा शङ्खं धमति, अर्थात् शङ्खस्य शङ्खेन शब्दं करोति इत्यर्थः। अग्निसंयोगः तत्र वेणुधमन्या अ, चुल्लिकायां धमति, अर्थात् तत्र चुल्लिकायां इति फूत्कारं कुर्मः खलु, अग्निं ज्वालयति इत्यर्थः। परन्तु अत्र शब्दार्थकः स्वीक्रियते एषः धातुः। पाणयः ध्मायन्ते अस्मिन् इति। अस्मिन्, अस्मिन् नाम अत्र इदं शब्दवाच्यः कः? अध्वा, मार्गः। नाम यस्मिन् अध्वनि, यस्मिन् अध्वा, अध्वानौ, अध्वानः एवं रूपाणि भवन्ति सप्तमी एकवचने। अध्वनि मार्गः इति अर्थः। यस्मिन् अध्वनि अथवा अस्मिन् अध्वनि अथवा यस्मिन् कस्मिन् अपि अध्वनि पाणयः ध्मायन्ते, सः अध्वा पाणिन्धमः भवति। पाणयोः ध्मायन्ते नाम अहं कृत्वा पश्यामि, शृण्वन्तु। श्रुतं महोदय किमपि? तत् महोदय, तत्र मार्गशब्दस्य कुत्र अस्ति? हा? पाणौ पाणयोः
मार्गशब्दः कुत्र अस्ति महोदय? एष मार्गवाचकः शब्दः अध्वा अत्र पश्य। ओ, अस्तु अस्तु, अध्वा अस्ति किल, ध्मायन्ति इति अस्तु, चिन्तयन्ति अस्ति, तत्र कुत्र अस्ति, अस्तु, अन्ते अस्ति तर्हि किल? अहं पाणी ध्मात्वा दर्शयामि एकवारं, श्रावयामि एकवारम्, अवधानं कुर्वन्तु। श्रुतं वा किमपि? न न श्रुतं। किमपि न श्रुतं वा? अस्तु तर्हि न एकक्षणम्, श्रुतं। एकक्षणम्, एकक्षणम्। हात् हस्तयोः मेलनेन तत्र आमामां, तदेव तदेव। वीडियो आन् कृतं भवता? दृश्यते किमपि? न वीडियो व्यजनं दृश्यते। अस्तु, एतत् पश्यन्तु। हा दृष्टं? हा, दृष्टं महोदय, अस्तु हा। अस्तु। तदेव। अस्तु। य नाम करताडनं, क्लैपिङ्ग् यथा कुर्मः खलु, तद्वत् हस्ताभ्यां कमपि शब्दं कुर्मः एवं रीत्या। महोदय, तर्हि तत्र अन्तिमवाक्यं पाणिं धमो अध्वा वा किमस्ति? अत्र अत्र उदाहरणं यत् साधनीयम् अस्ति तदस्ति पाणिन्धमः। पाणिन्धमः अध्वा किमर्थं तत्र मार्गे अध्वा करोति इति वा? विशेष्यपदम् अस्ति, पाणिन्धमः इत्येतस्य विशेष्यपदमस्ति। ओ एवम्, अस्तु। हम्म। अतः पाणयः ध्मायन्ते अस्मिन्, नाम हस्तानां हस्तैः शब्दः क्रियते यस्मिन् मार्गे, सः मार्गः पाणिन्धमः भवति। अग्रे पश्यन्तु, एकवारं समग्रम् अर्थमेव कथयामि, ततः रूपसिद्धिः तु बहु कष्टाय नास्ति। पश्यन्तु। अन्धकाराद्यावृतीत्यर्थः, नाम अन्धकारादिना आवृतः मार्गः, आवृतः अध्वा, सः पाणिन्धमः भवति। नाम तादृशमार्गः अस्ति यः अन्धकारेण आच्छादितः वर्तते। हम्म। तत्र वयं रात्रौ यदि गच्छन्तः स्मः, सविधे टार्च् नास्ति, अथवा प्रकाशस्य किमपि साधनं नास्ति, तर्हि तत्र तत्र हि सर्पाद्यपनोदनाय पाणयः शब्द्यन्ते। नाम यदा वयं मार्गे गच्छन्तः स्मः, कोऽपि कीटः, कोऽपि सर्पः, कश्चन प्राणी आगत्य अस्माकं तत्र हानिं न कुर्यात्, शरीरस्य अपायं न कुर्यात्, अतः वयं कञ्चन शब्दं कुर्मः। अतः हस्तेन वयम् उच्चैः तत्र करताडनं कुर्मः, यत् तस्मिन् अन्धकारावृते मार्गे अध्वनि अ, कश्चन यदि अन्यः सर्पादिः प्राणी वर्तते, तस्य अपनोदनं भवतु, नाम सः ततः गच्छेत्। कोऽपि आगच्छन्नस्ति, अतः मया मार्गः त्याज्यः, तस्य हानिः न करणीया, अथवा सः भीतिं प्राप्य इतस्ततः गच्छेत्। अतः पाणयः शब्द्यन्ते, तथा भवति। यदि अन्धकारे कदाचित् वयं गच्छामः, तदा एषः अनुभवः भवतां भवितुम् अर्हति। अत्र अस्माकं पर्वते किं भवति, अत्र गृहस्य समीपे एव व्याघ्रसिंहादयः प्रायः भ्रमन्तः भवन्ति। अतः वयं तेषाम् अपनोदनाय, अधुना तु कालः परिवर्तितः, अधुना तु बहिः एकं बृहद् गोलदीपं स्थापयामः, प्रकाशः भवति। पशूंश्च अन्तः सम्यक्तया तत्र जाले बद्ध्वा स्थापयामः, नाम तथा गृहं तथा निर्मितं भवति, जालाकारं तत्र बद्ध्वा स्थापयामः, येन सह व्याघ्रादयः पशूनां हानिं न कुर्युः। पुरा तथा भवति स्म। मम पितामहस्य काले, ततोपि पुराकाले एकः जनः तत्रैव उपविशति, नाम पशूनां समीपे एव तत्रैव शेते स्म, पुनः अग्निं ज्वालयति स्म, मध्ये मध्ये उच्चैः शब्दं करोति स्म, मुखेन वा हस्ताभ्यां वा, येन वन्यप्राणिनः समीपं नागच्छेयुः इति। अतः वर्तमानकालेपि एतादृशः प्रसङ्गः भवितुम् अर्हति। कदाचित् वयं गृहे एव विद्युत् गता अस्ति, अस्तु किमपि अत्र न भवेत् इति जागरूकतया प्रविशामः, तत्र कञ्चन शब्दं कुर्मः। अतः एतादृशः अध्वा पाणिन्धमः अध्वा भवति इति। अध्वा एव न, अन्यविधमपि अत्र विशेष्यम् अध्याहर्तुं शक्यते, परन्तु वाङ्मये तावत् प्रसिद्धरूपेण अध्वनः अर्थे एषः
शब्दः प्रयुज्यमानः वर्तते। तर्हि किं, विग्रहः तु ग्रन्थकारेण उक्तः एव, पाणयः ध्मायन्ते अस्मिन् इति। पाणि जस्, ध्मा खश्, खशः अवशिष्यते, शप् विकरणप्रत्ययः, ततः पाघ्राद्मास्थामनादानदृश्यर्थ इत्यादि सूत्रेण ध्मा स्थाने धम आदेश, पाणि धम शप खश, हम्म, पररूपं भविष्यति, पाणिं धम, मुमागमः अनुस्वारः, पुनः परसवर्णत्वेन नकारः एव लभ्यते, पाणिं धमः इति प्रयोगः सिद्धः भवति। एषः अध्वा पाणिं धमः अध्वा वर्तते। वस्तुतः लौकिकः एव एषः प्रयोगः, परन्तु अद्यतनकाले प्रायः एषः प्रयोगः, एतादृशः प्रयोगः लुप्ताः जाताः वर्तन्ते। किमर्थं? यतोहि मानवस्य जीवने अधुना अन्धकारः एव नास्ति। हम्म? नगरेषु भवामः चेत् तर्हि तत्र तु दिनं वा रात्रिः वा समाना भवति। यथा दिवा प्रकाशः भवति तद्वद् रात्रौ अपि सर्वत्र प्रकाशः भवति। गृहे चेत् बेड् स्विच् अस्ति, एकम् आन् कुर्मः यदि सर्वत्र प्रकाशः भवति। तथापि क्वचित् ग्रामे एषः प्रयोगः व्यवहारे कदाचित् जीवन् स्यात् अधुनापि। भारते तादृशः ग्रामः अधुनापि वर्तन्ते, आदिवासीजनानां यत्र विद्युत् न प्राप्ता वर्तते, तादृशी स्थितिः अस्ति अधुनापि भारतस्य। तर्हि अथवा विद्युत् कदाचित् गच्छति यदि, अथवा तादृशमार्गे पतिताः स्मः, तर्हि तत्र मानवः स्वभावेन तथा शब्दं कुर्यात्। परन्तु यः कुर्वन् अस्ति सः संस्कृतज्ञः न भवति। अतः सः कथं वदेत् यत् एषः अध्वा पाणिन्धमः वर्तते। अतः अस्माभिरेव तत्र एतादृशप्रयोगाणां तत्र कथम् एप्लिकेशन् कस्मिंश्चित् काले जातम् आसीत्, अथवा प्रयोगाः एते व्यवह्रियन्ते स्म इति तत्र चिन्तनीयं भवति। स्पष्टं वा मान्यः? आं महोदय, स्पष्टमस्ति। तर्हि अग्रिमं सूत्रं प्रविशामः। अग्रे सूत्रं वर्तते कश् कच् आरभ्यते किल, कश् समाप्तम्। हा खश् खच्, इति खशः, कच् आरभ्यते। इदं खच् प्रत्ययः अग्रे उच्यते। प्रियवशे वदः खच् इति अस्ति। हा, तत्र प्रियवशे इति सप्तम्यन्तं भवति, वदः इति पञ्चम्यन्तं भवति, खच् इति प्रथमान्तं भवति। प्रियश्च वशश्च, प्रियवशं, तस्मिन् प्रियवशे समाहारद्वन्द्वः भवति। कर्मण्यनित्यतः कर्मणीत्यत् अनुवर्तते, धातोः प्रत्ययः परश्च एतेषां च अधिकाराः अत्र सम्बद्धाः भवन्ति। सूत्रार्थः सरलः एव। अतएव ग्रन्थकारेण सूत्रार्थः न कृतः, अस्माभिः स्वयम् अवगन्तव्यः। प्रिय इति उपपदे, वश इति च उपपदे सति, तदपि उभयमपि कर्मभूतम् उपपदं भवेत्। वद् इति धातोः खश् इति प्रत्ययः भवति इति अस्य सूत्रस्य अर्थः भवति। उदाहरणं, प्रियं वदः। हम्म? प्रियं वदति इति प्रियं वद, प्रियं वदति इति लौकिकविग्रहः भविष्यति, अन्यत् कार्यं भवन्तः जानन्ति एव। प्रियं, प्रिय इति कर्मण्युपपदे वद धातोः खच् प्रत्ययः, खचः अवशिष्यते, प्रियं वद अप्रियं वद, शप् अत्र न भविष्यति, अतः तदर्थं सार्वधातुक संज्ञा अपेक्षिता। कर्तृर्थे सार्वधातुके परे सार्वधातुक संज्ञा च तिङां भवति, शिताञ्च भवति। खच् तु न तिङ् न च शित्, अतः शपः प्रसङ्गः नास्ति। खसि सति तु शपः प्रसङ्गः भवति स्म, यतः सः शित् आसीत्, शित्वात् तस्य सार्वधातुक संज्ञा आसीत्, अतः कारणात्। अस्तु, तर्हि यः प्रियं वदति सः प्रियं वदः, या प्रियं वदति सा प्रियं वदा। अस्तु, वशं वदः इति अग्रिमम् उदाहरणमत्र दृश्यते। हम्म? तर्हि अत्रापि तद्वदेव विग्रहः, वशं वदति। हम्म? सः वशं वदः भवति।
नाम तत्र कस्यचित् वशे स्थितः सन् कथयति इति भावः। नाम आज्ञाकारी, तस्य अनुसरणं करोति, आदेशपालनं करोति यः सः वशं वदः। बहवः विद्वांसः लिखन्ति, प्राक्कथने वा पुस्तकसमाप्तौ वा अथवा क्वचित् सिद्धान्तस्य अन्ते वा लिखन्ति इति विदुषां वशं वदः अमुकः आचार्यः। अर्थात् अहं स्वतन्त्रः नास्मि, अहं तु विदुषां वशे अस्मि, तेषाम् अधीने अस्मि, विदुषाम् आज्ञाकारी अस्मि। तादृशं तेषां तादृशं नाम तेषां मयि वशः वर्तते, अतः अहं तादृशं वशं सर्वदा वदामि। अतः अहं वशं वदः अस्मि, अथवा भरतः श्रीरामस्य वशं वदः अस्ति। एवं रीत्या अत्र उदाहरणं भवति। अन्या प्रक्रिया सर्वापि प्रियं वदः इति वदेव भवति। भिन्नः अत्र विचारः नास्ति। अवगतं वा मान्यः? आं महोदय। इदानीम् अत्र कानिचन वार्तिकानि सन्ति, यतः गमेः सुपि वाच्यः, अपि च विहायसो विह इति वाच्यम्, अपि च खच्चडिद्वा वाच्यः। इमानि वार्तिकानि अपि खचः प्रसङ्गे वर्तन्ते। गमेः सुपि वाच्यः इति वार्तिकस्य पठनात् पूर्वम् एकं सूत्रम् आलोचनीयं महोदय, क्षम्यतां, तत्र प्रियं वदः इति मुमागमः भवति वा कष् इति प्रत्ययेन? हा, मुमागमः तु भवति तर्हि तत्र। प्रियं वदति इति स्मात् विग्रहवाक्यात् द्वितीयमकारः आगच्छति वा? एकं दर्शयामि। हा, न, मकारः न आगमिष्यति। अत्र रूपद्वयं भविष्यति। प्रियं वदः नाम मोनुस्वारः इत्यनेन अनुस्वारः सत्यं। मुमागमः भवति वा न नास्ति वा? भवति खलु। यतः मुमागमः केन उच्यते? अरुर्द्विषदजन्तस्य मुम्, तदर्थं असत्यं। परतः खष् इति अस्ति इति खिदन्तः कारणात्। अपेक्षितः। खश् हा इति खिदन्तः। खश् अपि खित् वर्तते, खच् अपि खित् वर्तते। सत्यं। अतः यदि मकारः आगच्छति तर्हि तत्र प्रिया। मोनुस्वारः। हा, प्रिया। ओके, प्रातिपदिकं स्वीकर्तव्यं। प्रिया योगः मकारः योगः वद इति भवति वा? अस्तु अस्तु। मोनुस्वारः अस्तु। इत्यनेन मुमः मकारस्य अनुस्वारः भवति। अस्तु, अवगतम् अवगतम्। वशं वदः इत्यत्रापि तथैव। हम्म, तत्र हा, एकं सूत्रम् अस्ति, गमश्च इति। एकवारं पठामः, पश्यामः। गमश्च इति अस्ति, पश्यन्तु। किं कथयति? गमेः धातोः नाम गम धातोः सुप्युपदे संज्ञायां विषये खच् प्रत्ययः भवति। सम्यक्। वयं स्मः, कुत्र स्मः? वयं स्मः अत्र, प्रियवशे वदः खच्। एतद् अस्ति सूत्रम्, अष्टात्रिंशं सूत्रं वर्तते। गमश्च इति सप्तचत्वारिंशं सूत्रं वर्तते। अस्य अर्थं पश्यन्तु, अवधानं कुर्वन्तु। गमेः धातु नाम गम्यः धातुः वर्तते, तस्मात् खच् इति प्रत्ययः भवति कदा? सुप्युपपदे नाम सुबन्तम् उपपदं यदा किञ्चन भवति तदा। सम्यक्। अस्तु, इदानीं वार्तिकं प्रति आगच्छामः। तत् सूत्रं मया किमर्थं दर्शितं तस्य विषये अधुना ज्ञातं भविष्यति। किं कथयति? गमेः सुपि वाच्यः। तर्हि वार्तिकस्य अर्थः भवति, सुबन्तं किमपि उपपदं, यत्किमपि सुबन्तम् उपपदं भवति, तदा गमधातोः खच् प्रत्ययः वक्तव्यः इति वार्तिकस्य अर्थः। तर्हि एतत् सूत्रं तु, एतत् कार्यं तु गमश्च इति सूत्रेणापि भवत्येव खलु। अधुनैव अस्माभिः तत्र गमश्च इति सूत्रं दर्शितम्।
तर्हि एतस्य वार्तिकस्य अपेक्षा का इति चेत् तत् कथयति। असंज्ञार्थमिदम्। हम्म। गमश्च इत्यनेन सूत्रेण तु संज्ञायां सुबन्ते उपपदे गम धातोः खच् प्रत्ययः उच्यते। एतेन वार्तिकेन तु असंज्ञायामपि खच् प्रत्ययः भवतु, अतः विधानं खचः क्रियते। एतदर्थम् अस्य वाक्यस्य, अस्य वार्तिकस्य अपेक्षा अस्ति। यद्यपि अधुना तु भवतां मनसि एषः प्रश्नः नोत्पद्यते स्म। यदा भवन्तः अग्रे क्रमेण गमश्च इति सूत्रं पठन्तः अग्रे गच्छन्ति स्म, तदा एषः विषयः बुद्धौ आगच्छति स्म। अरे, एतत्तु वार्तिकेन पठितमासीत्, तर्हि सूत्रं किमर्थम्, अथवा सूत्रमस्ति तर्हि वार्तिकं किमर्थम् इति चेत् तस्य स्पष्टताम् अधुनैव ग्रन्थकारः कुर्वन् अस्ति। गमश्च इति सूत्रं संज्ञार्थम्, एतद् वार्तिकं तु असंज्ञार्थम्, एतावानेव भेदः। तर्हि उदाहरणं पश्यन्तु। मितङ्गमो हस्ति इति अस्ति। हम्म? अस्य मितङ्गमः नाम मितशब्दः किञ्चिदर्थे प्रयुज्यते, न्यूनार्थे प्रयुज्यते। हम्म? अतः मितं गच्छति इति मितङ्गमः, एवम् अत्र विग्रहः क्रियते। नाम हस्ति, हस्ति अर्थात् गजः। गजः बहु न चलति अथवा बहु चलितुं नेच्छति, भारकायः भवति, नाम तस्य काये भारः भवति। हम्म? अतः एकत्रैव सर्वं लब्धं चेत् पर्याप्तं मम कृते भोक्तुं, यदि अत्रैव भुक्त्वा अत्रैव स्थास्यामि, अत्रैव शयनं स्नानार्थं च तडागः अस्ति चेत् पर्याप्तं, बहु दूरे गन्तव्यमिति नास्ति। नाम किञ्चिदेव चलति हस्ति, तस्य स्वभावः। अतः मितं गच्छति इति विग्रहे मित इति कर्मणि उपपदे गम धातोः खच् प्रत्यय, खचः अ अवशिष्यते। मित गम अ क्षन्तव्यं। मित गम अ, मित गम, अरुर्धुषदन्तस्य मुमित्यनेन मुमागमः, मित म गम, मकारस्य अनुस्वारः, मितं गम, अनुस्वारस्य यि परसवर्णः इत्यनेन परसवर्णत्वेन अनुस्वारस्य ङ इति भवति। मितङ्गम इति उदाहरणं सिद्धं भवति। एवमेव हस्ति एव मितङ्गमः इति न भवितुमर्हति। यः कोऽपि यः मितं चलति, नाम किञ्चित् चलति, अधिकं न चलति, सः मितङ्गमः भवितुम् अर्हति इति। स्पष्टं वा मान्यः? आं महोदय, स्पष्टमस्ति। अग्रे अग्रे पठामः वार्तिकम्। अग्रिमकक्षां कुर्मः महोदय। अस्तु, तर्हि अद्य एतावदेव भवतु। अ, विहायसो विह इति वाच्यम् इत्यतः अग्रे तर्हि पठिष्यामः। अद्यतनपाठमादाय कोऽपि प्रश्नः अस्ति चेत् उपस्थाप्यताम्, अन्यथा वयं मङ्गलाचरणं कुर्मः। तत्र महोदय, तत्र कश् अपि च कच् इति द्वयोः भेदः अस्ति, सार्वधातुकप्रत्ययः अस्ति इति एव भेदः अस्ति आम् किल? आम् आम् आम्। आ, यदि सार्वधातुकप्रत्ययः तत्र शप् विधानं भवति, अत्र तु सार्वधातुकप्रत्ययः नास्ति इति कारणात् यद्यपि टप् न भवति। मुमागमः द्वयोः समानः अस्ति, हम्म। तथापि तत्र शप् विधानं न भवति इति एव विशेषः किल? अमुमागमः तु भवति, शप् शप् न भवति तावदेव, यतः हा हा, खच् अस्तु, नो सार्वधातुकः चेत् नास्ति। अस्तु, नो चेत् पुनः वयं खच् चित् अपि अस्ति, तत्र स्वरः अपि प्रयोजनं भवति, दर्शयामि। स्वर चित् इत्यनेन किं भवति? तद् स्वरकाण्डे हा एका हा, चितमाश्रित्य एका स्वरव्यवस्था अस्ति, अत्र पश्यतु। 61163 अस्ति, चितः इति दृश्यते सिक्स् सूत्रम्। न दृष्टि न दृश्यते महोदय। एकक्षणं दर्शयामि दर्शयामि दर्शयामि। सूत्रं किमस्ति? सिक्स् तिष्ठ। वन् चितः, एतदेव सूत्रं पश्यतु, अत्र दृश्यते अधुना। हा, दृश्यते हा, महोदय। अस्य अर्थं पश्यतु भवति। चितान्तो उदात्तो भवति, तादृशः शब्दः यः चितः अन्ते यस्य भवति। चितः अस्तु, अन्तः उदात्तः भवति, नाम चित् स्वरः, नाम चित् प्रत्ययः यत्र भवति तस्य उदात्तता भवति, अतः स्वरः अपि प्रयोजनं भवति। तत्र एवं उदाहरणं ददाति। भञ्जभासमिदो घुरुच्, घुरुच् प्रत्ययः अपि चित् अस्ति, अतः अत्र चिदाश्रितः
उदात्तस्वरः प्रवर्तते, अतः स्वरे विशेषाः भवन्ति इत्यपि अस्ति। आगस्त्यकौण्डिन्ययोरगस्त्यकुण्डिनच्, कुण्डिनच् प्रत्ययः भवति। कुण्डिनच् इति प्रकृते आदेशः भवति किमपि। अत्रापि चित्वात् तत्र उदात्तस्वरः भवति। अर्थनिर्णये च स्वराणां योगदानं भवति, तद्वयं स्वरप्रकरणे पठिष्यामः। अतः आम्, आम्, चित्करणे इदमपि प्रयोजनं भवति, किञ्च शपः प्रवृत्तिः नापेक्षिता, एतदपि प्रयोजनम् अस्ति खलु। आम् महोदय, वदतु। तर्हि मङ्गलाचरणं कुर्मः। ॐ विश्वानिलेव सवितर्दुरितानि परासुव, यद्भद्रं तन्न आसुव। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हन्ति जनैर्गुण्यैर्महर्षिभिरहर्दिवन्, तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। एवञ्च वैयाकरण सिद्धांत कौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणस्य अस्य त्रिचत्वारिंश एष पाठः अस्माकं क्रमे सम्पन्नतामगात्। अग्रिमे पाठे अग्रिमं विषयमादाय पुनरुपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। मन्यः। शुभदिनम्।